अहं वदामि अनुगमनं कुरु। अस्तु। अस्तु। जन्मदिनस्य हार्दाः शुभाशयाः। उत्तमम्। जन्मदिनमिदं अयि प्रियसखे, जन्मदिनमिदं अयि प्रियसखे, शन्तनोतु ते सर्वदा मुदम्। अम्ब, जानासि वा संस्कृते हैप्पी बर्थडे कथं वक्तव्यं जानासि वा? न जानामि। तिष्ठ, अहं वदामि अनुगमनं कुरु। अस्तु। अस्तु। जन्मदिनस्य हार्दाः शुभाशयाः। उत्तमम्। जन्मदिनमिदं अयि प्रियसखे, जन्मदिनमिदं अयि प्रियसखे, शन्तनोतु ते सर्वदा मुदम्, शन्तनोतु ते सर्वदा मुदम्। अम्ब, जानासि वा संस्कृते हैप्पी बर्थडे कथं वक्तव्यं जानासि वा? न जानामि। तिष्ठ, अहं वदामि अनुगमनं कुरु। अस्तु। अस्तु। जन्मदिनस्य हार्दाः शुभाशयाः। उत्तमम्। जन्मदिनमिदं अयि प्रियसखे, जन्मदिनमिदं अयि प्रियसखे, शन्तनोतु ते सर्वदा मुदम्, शन्तनोतु ते सर्वदा मुदम्। अम्ब, जानासि वा संस्कृते हैप्पी बर्थडे कथं वक्तव्यं